श्री विष्णु सतनाम स्तोत्रम्। नारद उवाच ओं वासुदेवं हृषीकेशं वामनं जलसायिनं जनार्दनं हरिकृष्णं श्रीवक्षं गरुडध्वजं वाराहं पुण्डरीकाक्षं नृसिंहं नरकान्तकम् अव्यक्तं शाश्वतं विष्णुं अनन्तं अजमव्ययं नारायणं गदाधक्षं गोविन्दं कीर्तिभाजनं गोवर्धनुधरं देवं भूधरं भुवनेश्वरं वेत्तारं यज्ञपुरुषं यज्ञेशं यज्ञवाहकं चक्रपाणिं गदापाणिं शङ्खपाणिं नरोत्तमं वैकुण्ठं दुष्टदमनं भूगर्भं पीतवाससं त्रिविक्रमं त्रिकालज्ञं त्रिमूर्तिं नन्दिकेश्वरं रामं रामं हयग्रीवं भीमं रौद्रं भवोद्भवं श्रीपतिं श्रीधरं श्रीशं मङ्गलं मङ्गलायुधं दामोदरं दमोपेतं केशवं केशिसूदनं वरेण्यं वरदं विष्णुं आनन्दं वसुदेवजं हिरण्यरेतसं दीप्तं पुराणं पुरुषोत्तमं सकलं निष्कलं शुद्धं निर्गुणं गुणशाश्वतं हिरण्यतनुसङ्काशं सूर्यायुत्समप्रभं मेघश्यामं चतुर्बाहुं कुशलं कमलेक्षणं ज्योतिरूपमरूपं च स्वरूपं रूपसंस्थितं सर्वज्ञं सर्वरूपस्थं सर्वेषां सर्वतोमुखं ज्ञानं कूटस्थलमचलं ज्ञानदं परमं प्रभुं योगीशां योगनिष्णातं योगिनं योगरूपिणम् ईश्वरं सर्वभूतानां वन्दे भूतमयं प्रभुम् इति नाम शतं दिव्यं वैष्णवं खलु पापहं व्यासेन कथितं पूर्वं सर्वपापप्रणाशनं यः पठेत् प्रातरुत्थाय स भवेद् वैष्णवो नरः सर्वपापविशुद्धात्मा विष्णुसायुज्यमवाप्नुयात् चान्द्रायण सहस्राणि कन्यादानि शतानि च गवां लक्षसहस्राणि मुक्तिभागी भवेन्नरः अश्वमेधायुतं पुण्यं फलं प्राप्नोति मानवः। श्रीविष्णु स्तोत्रम्। अर्जुन उवाच किं नु नाम सहस्राणि जपते च पुनः पुनः यानि नामानि दिव्यानि तानि चाचक्ष केशव। श्रीभगवानुवाच मत्स्यं कूर्मं वराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमालिं हलायुधं गोवर्धनं हृषीकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदांगं गरुडध्वजं अनन्तं कृष्णगोपालं जपतो नास्ति पातकं गवां कोटिप्रदानस्य अश्वमेधशतस्य च कन्यादान सहस्राणां फलं प्राप्नोति मानवः। अमायां वा पौर्णमास्याम् एकादश्यां तथैव च सन्ध्याकाले स्मरे नित्यं प्रातः काले तथैव च मध्याह्ने च जपन् नित्यं सर्वपापैः प्रमुच्यते। श्री शालिग्राम स्तोत्रम्। ओम अस्य श्री शालिग्राम स्तोत्र मंत्रस्य श्री भगवान ऋषिः नारायणो देवता अनुष्टुप् छन्दः
श्री शालिग्राम स्तोत्र मंत्र जपे विनियोगः। युधिष्ठिरुवाच श्रीदेव देव देवेश देवतार्चनमुत्तमं तत्सर्वं श्रोतुमिच्छामि ब्रूहि मे पुरुषोत्तम। श्रीभगवानुवाच गण्डक्यां चोत्तरे तीरे गिरिराजस्य दक्षिणे 10 योजन विस्तीर्णा महाक्षेत्रवसुन्धरा। शालग्रामो भवेद्देवो देवी द्वारावती भवेत्। उभयो संगमो यत्र मुक्तिस्तत्र न संशयः। शालग्रामशिला यत्र यत्र द्वारावती शिला। उभयो संगमो यत्र मुक्तिस्तत्र न संशयः। आजन्मकृत पापानां प्रायश्चित्तं य इच्छति शालग्रामशिलावारि पापहारी नमोस्तुते। अकाल मृत्युहरणं सर्वव्याधिविनाशनं विष्णोः पादोदकं पीत्वा शिरसा धारयाम्यहं। शङ्खमध्ये स्थितं तूयं भ्रामितं केशवोपरि। अंगलग्नं मनुष्याणां ब्रह्महत्यादिकं दहेत्। स्नानोदकं पिबे नित्यं चक्राङ्कितशिलोद्भवं। प्रक्षालयुत्शुद्धं तत्तूयं ब्रह्महत्यां व्यपोहति। अग्निष्टोमसहस्राणि वाचपेयशतानि च सम्यक् फलमवाप्नोति विष्णुर्नैवेद्यभक्षणात्। नैवेद्ययुक्तां तुलसीं च मिश्रितां विशेषतः पादजलेन विष्णोः योष्णाति नित्यं पुरतो मुरारे। प्राप्नोति यज्ञायुतकोटिपुण्यं खण्डिता स्फुटिता भिन्ना वह्नि दग्धास्तथैव च। शालग्रामशिला यत्र यत्र दोषो न विद्यते न मन्त्रः पूजनं नैव न तीर्थं न च भावना न स्तुतिर्नोपचारस्य शालग्रामशिलार्चने। ब्रह्महत्यादिकं पापं मनोवाक्ययसम्भवं शीघ्रं नश्यन्ति तत्सर्वं शालग्रामशिलार्चनात्। नानावर्णमयं चैव नानाभोगेन वेष्टितं तथा वरप्रसादेन लक्ष्मीकान्तं वदाम्यहं। नारायणोद्भवो देवश्चक्रमध्ये च कर्मणा तथा वरप्रसादेन लक्ष्मीकान्तं वदाम्यहं। कृष्णे शिलातरे यत्र सूक्ष्मं चक्रं च दृश्यते सौभाग्यं सन्ततिं धत्ते सर्वसौख्यं ददाति च। वासुदेवस्य चिह्नानि दृष्ट्वा पापै प्रमुच्यते। श्रीधरः सुकरे वामे हरिर्वर्णस्तु दृश्यते। वराहरूपिणं देवं कूर्माङ्गैरभिचिह्नितं गोपदं तत्र दृश्येत वराहं वामनं तथा। पीत्रवर्णं तु देवानां रक्तवर्णं भयावहं। नारसिंहो भवेद्देवो मोक्षदं च प्रकीर्तितं। शङ्खचक्रगदा कूर्म शङ्खो यत्र प्रदिश्यते। शङ्खवर्णस्य देवानां वामे देवस्य लक्षणं। दामोदरं तथा स्थूलं मध्ये चक्रं प्रतिष्ठितं। पूर्वद्वारेण संकीर्ण पीतरेखा च दृश्यते। छत्राकारे भवेद्राज्यं वर्तुले च महाश्रियः। चिपटे च महादुःखं शूलाग्रे तु रणं ध्रुवं। ललाटे शेषभोगस्तु शिरोपरि सुकाञ्चनं। चक्रकाञ्चनवर्णानां वामदेवस्य लक्षणं। वामपार्श्वे च वै चक्रे कृष्णवर्णस्तु पिङ्गलं। लक्ष्मी नृसिंहदेवानां पृथक् वर्णस्तु दृश्यते। श्रीविष्णोः शतनाम स्तोत्रम्
नारद उवाच ॐ वासुदेवं हृषीकेशं वामनं जलसायिनं जनार्दनं हरिकृष्णं श्रीवक्षं गरुडध्वजं वाराहं पुण्डरीकाक्षं नृसिंहं नरकान्तकम् अव्यक्तं शाश्वतं विष्णुम् अनन्तं अजमव्ययं नारायणं गदाधक्षं गोविन्दं कीर्तिभाजनं गोवर्धनुधरं देवं भूधरं भुवनेश्वरं वेत्तारं यज्ञपुरुषं यज्ञेशं यज्ञवाहकं चक्रपाणिं गदापाणिं शङ्खपाणिं नरोत्तमं वैकुण्ठं दुष्टदमनं भूगर्भं पीतवाससं त्रिविक्रमं त्रिकालज्ञं त्रिमूर्तिं नन्दिकेश्वरं रामं रामं हयग्रीवं भीमं रौद्रं भवोद्भवं श्रीपतिं श्रीधरं श्रीशं मङ्गलं मङ्गलायुधं दामोदरं दमोपेतं केशवं केशिसूदनं वरेण्यं वरदं विष्णुम् आनन्दं वसुदेवजं हिरण्यरेतसं दीप्तं पुराणं पुरुषोत्तमं सकलं निष्कलं शुद्धं निर्गुणं गुणशाश्वतं हिरण्यतनुसङ्काशं सूर्यायुत्समप्रभं मेघश्यामं चतुर्बाहुं कुशलं कमलेक्षणं ज्योतिरूपमरूपं च स्वरूपं रूपसंस्थितं सर्वज्ञं सर्वरूपस्थं सर्वेषां सर्वतोमुखं ज्ञानं कूटस्थलमचलं ज्ञानदं परमं प्रभुं योगीशां योगनिष्णातं योगिनं योगरूपिणम् ईश्वरं सर्वभूतानां वन्दे भूतमयं प्रभुम् इति नाम शतं दिव्यं वैष्णवं खलु पापहं व्यासेन कथितं पूर्वं सर्वपापप्रणाशनं यः पठेत् प्रातरुत्थाय स भवेद् वैष्णवो नरः सर्वपापविशुद्धात्मा विष्णुसायुज्यमवाप्नुयात् चान्द्रायणसहस्राणि कन्यादानि शतानि च गवां लक्षसहस्राणि मुक्तिभागी भवेन्नरः अश्वमेधायुतं पुण्यं फलं प्राप्नोति मानवः। श्रीविष्णुस्तोत्रम् अर्जुन उवाच किं नु नाम सहस्राणि जपते च पुनः पुनः यानि नामानि दिव्यानि तानि चाचक्ष केशव। श्रीभगवानुवाच मत्स्यं कूर्मं वराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमालिं हलायुधं गोवर्धनं हृषीकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदांगं गरुडध्वजं अनन्तं कृष्णगोपालं जपतो नास्ति पातकं गवां कोटिप्रदानस्य अश्वमेधशतस्य च कन्यादानसहस्राणां फलं प्राप्नोति मानवः। अमायां वा पौर्णमास्याम् एकादश्यां तथैव च सन्ध्याकाले स्मरे नित्यं प्रातः काले तथैव च मध्याह्ने च जपन् नित्यं सर्वपापैः प्रमुच्यते। श्रीशालिग्रामस्तोत्रम् ॐ अस्य श्री शालिग्रामस्तोत्रमन्त्रस्य श्री भगवान् ऋषिः नारायणो देवता अनुष्टुप् छन्दः श्री शालिग्रामस्तोत्रमन्त्र जपे विनियोगः
युधिष्ठिरुवाच श्रीदेवदेव देवेश देवतार्चनमुत्तमं तत्सर्वं श्रोतुमिच्छामि ब्रूहि मे पुरुषोत्तम। श्रीभगवानुवाच गण्डक्यां चोत्तरे तीरे गिरिराजस्य दक्षिणे 10 योजन विस्तीर्णा महाक्षेत्रवसुन्धरा सालग्रामो भवेद्देवो देवी द्वारावती भवेत् उभयो संगमो यत्र मुक्तिस्तत्र न संशयः सालग्रामशिला यत्र यत्र द्वारावती शिला उभयो संगमो यत्र मुक्तिस्तत्र न संशयः आजन्मकृत पापानां प्रायश्चित्तं य इच्छति सालग्रामशिलावारि पापहारी नमोस्तुते अकाल मृत्युहरणं सर्वव्याधिविनाशनं विष्णोः पादोदकं पीत्वा शिरसा धारयाम्यहं शङ्खमध्ये स्थितं तूयं भ्रामितं केशवोपरि अंगलग्नं मनुष्याणां ब्रह्महत्यादिकं दहेत् स्नानोदकं पिबे नित्यं चक्राङ्कितशिलोद्भवं प्रक्षालयुत्शुद्धं तत्तूयं ब्रह्महत्यां व्यपोहति अग्निष्टोमसहस्राणि वाचपेयशतानि च सम्यक् फलमवाप्नोति विष्णुर्नैवेद्यभक्षणात् नैवेद्ययुक्तां तुलसीं च मिश्रितां विशेषतः पादजलेन विष्णोः योष्णाति नित्यं पुरतो मुरारे प्राप्नोति यज्ञायुतकोटिपुण्यं खण्डिता स्फुटिता भिन्ना वह्नि दग्धास्तथैव च सालग्रामशिला यत्र यत्र दोषो न विद्यते न मन्त्रः पूजनं नैव न तीर्थं न च भावना न स्तुतिर्नोपचारस्य सालग्रामशिलार्चने ब्रह्महत्यादिकं पापं मनोवाक्ययसम्भवं शीघ्रं नश्यन्ति तत्सर्वं सालग्रामशिलार्चनात् नानावर्णमयं चैव नानाभोगेन वेष्टितं तथा वरप्रसादेन लक्ष्मीकान्तं वदाम्यहं नारायणोद्भवो देवश्चक्रमध्ये च कर्मणा तथा वरप्रसादेन लक्ष्मीकान्तं वदाम्यहं कृष्णे शिलातरे यत्र सूक्ष्मं चक्रं च दृश्यते सौभाग्यं सन्ततिं धत्ते सर्वसौख्यं ददाति च वासुदेवस्य चिह्नानि दृष्ट्वा पापै प्रमुच्यते श्रीधरः सुकरे वामे हरिर्वर्णस्तु दृश्यते वराहरूपिणं देवं कूर्माङ्गैरभिचिह्नितं गोपदं तत्र दृश्येत वराहं वामनं तथा पीत्रवर्णं तु देवानां रक्तवर्णं भयावहं नारसिंहो भवेद्देवो मोक्षदां च प्रकीर्तितं शङ्खचक्रगदा कूर्म शङ्खो यत्र प्रदिश्यते शङ्खवर्णस्य देवानां वामे देवस्य लक्षणं दामोदरं तथा स्थूलं मध्ये चक्रं प्रतिष्ठितं पूर्वद्वारेण संकीर्ण पीतरेखा च दृश्यते छत्राकारे भवेद्राज्यं वर्तुले च महाश्रियः चिपटे च महादुःखं शूलाग्रे तुरलं ध्रुवं ललाटे शेषभोगस्तु शिरोपरि सुकाञ्चनं चक्रकाञ्चनवर्णानां वामदेवस्य लक्षणं वामपार्श्वे च वै चक्रे कृष्णवर्णस्तु पिङ्गलं लक्ष्मीनृसिंहदेवानां पृथक् वर्णस्तु दृश्यते। श्रीविष्णोः शतनाम स्तोत्रम्। नारद उवाच
ॐ वासुदेवं हृषीकेशं वामनं जलसायिनं जनार्दनं हरिकृष्णं श्रीवक्षं गरुडध्वजं वाराहं पुण्डरीकाक्षं नृसिंहं नरकान्तकम् अव्यक्तं शाश्वतं विष्णुम् अनन्तं अजमव्ययं नारायणं गदाधक्षं गोविन्दं कीर्तिभाजनं गोवर्धनुधरं देवं भूधरं भुवनेश्वरं वेत्तारं यज्ञपुरुषं यज्ञेशं यज्ञवाहकं चक्रपाणिं गदापाणिं शङ्खपाणिं नरोत्तमं वैकुण्ठं दुष्टदमनं भूगर्भं पीतवाससं त्रिविक्रमं त्रिकालज्ञं त्रिमूर्तिं नन्दिकेश्वरं रामं रामं हयग्रीवं भीमं रौद्रं भवोद्भवं श्रीपतिं श्रीधरं श्रीशं मङ्गलं मङ्गलायुधं दामोदरं दमोपेतं केशवं केशिसूदनं वरेण्यं वरदं विष्णुम् आनन्दं वसुदेवजं हिरण्यरेतसं दीप्तं पुराणं पुरुषोत्तमं सकलं निष्कलं शुद्धं निर्गुणं गुणशाश्वतं हिरण्यतनुसङ्काशं सूर्यायुत्समप्रभं मेघश्यामं चतुर्बाहुं कुशलं कमलेक्षणं ज्योतिरूपमरूपं च स्वरूपं रूपसंस्थितं सर्वज्ञं सर्वरूपस्थं सर्वेषां सर्वतोमुखं ज्ञानं कूटस्थलमचलं ज्ञानदं परमं प्रभुं योगीशां योगनिष्णातं योगिनं योगरूपिणम् ईश्वरं सर्वभूतानां वन्दे भूतमयं प्रभुम् इति नाम शतं दिव्यं वैष्णवं खलु पापहं व्यासेन कथितं पूर्वं सर्वपापप्रणाशनं यः पठेत् प्रातरुत्थाय स भवेद् वैष्णवो नरः सर्वपापविशुद्धात्मा विष्णुसायुज्यमवाप्नुयात् चान्द्रायणसहस्राणि कन्यादानि शतानि च गवां लक्षसहस्राणि मुक्तिभागी भवेन्नरः अश्वमेधायुतं पुण्यं फलं प्राप्नोति मानवः। श्रीविष्णुस्तोत्रम् अर्जुन उवाच किं नु नाम सहस्राणि जपते च पुनः पुनः यानि नामानि दिव्यानि तानि चाचक्ष केशव। श्रीभगवानुवाच मत्स्यं कूर्मं वराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमालिं हलायुधं गोवर्धनं हृषीकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदांगं गरुडध्वजं अनन्तं कृष्णगोपालं जपतो नास्ति पातकं गवां कोटिप्रदानस्य अश्वमेधशतस्य च कन्यादानसहस्राणां फलं प्राप्नोति मानवः। अमायां वा पौर्णमास्याम् एकादश्यां तथैव च सन्ध्याकाले स्मरे नित्यं प्रातः काले तथैव च मध्याह्ने च जपन् नित्यं सर्वपापैः प्रमुच्यते। श्रीशालिग्रामस्तोत्रम् ॐ अस्य श्री शालिग्रामस्तोत्रमन्त्रस्य श्री भगवान् ऋषिः नारायणो देवता अनुष्टुप् छन्दः श्री शालिग्रामस्तोत्रमन्त्र जपे विनियोगः
युधिष्ठिरुवाच श्रीदेवदेव देवेश देवतार्चनमुत्तमम् तत्सर्वं श्रोतुमिच्छामि ब्रूहि मे पुरुषोत्तमा। श्रीभगवानुवाच गण्डक्यां चोत्तरे तीरे गिरिराजस्य दक्षिणे 10 योजनविस्तीर्णा महाक्षेत्रवसुन्धरा। सालग्रामो भवेद्देवो देवी द्वारावती भवेत्। उभयो संगमो यत्र मुक्तिस्तत्र न संशयः। सालग्रामशिला यत्र यत्र द्वारावती शिला। उभयो संगमो यत्र मुक्तिस्तत्र न संशयः। आजन्मकृत पापानां प्रायश्चित्तं य इच्छति सालग्रामशिलावारि पापहारी नमोस्तुते। अकाल मृत्युहरणं सर्वव्याधिविनाशनं विष्णोः पादोदकं पीत्वा शिरसा धारयाम्यहं। शङ्खमध्ये स्थितं तूयं भ्रामितं केशवोपरि। अंगलग्नं मनुष्याणां ब्रह्महत्यादिकं दहेत्। स्नानोदकं पिबे नित्यं चक्राङ्कितशिलोद्भवं। प्रक्षालयुत्शुद्धं तत्तूयं ब्रह्महत्यां व्यपोहति। अग्निष्टोमसहस्राणि वाचपेयशतानि च सम्यक् फलमवाप्नोति विष्णुर्नैवेद्यभक्षणात्। नैवेद्ययुक्तां तुलसीं च मिश्रितां विशेषतः पादजलेन विष्णोः योष्णाति नित्यं पुरतो मुरारे। प्राप्नोति यज्ञायुतकोटिपुण्यं खण्डिता स्फुटिता भिन्ना वह्नि दग्धास्तथैव च। सालग्रामशिला यत्र यत्र दोषो न विद्यते न मन्त्रः पूजनं नैव न तीर्थं न च भावना न स्तुतिर्नोपचारस्य सालग्रामशिलार्चने। ब्रह्महत्यादिकं पापं मनोवाक्ययसम्भवं शीघ्रं नश्यन्ति तत्सर्वं सालग्रामशिलार्चनात्। नानावर्णमयं चैव नानाभोगेन वेष्टितं तथा वरप्रसादेन लक्ष्मीकान्तं वदाम्यहं। नारायणोद्भवो देवश्चक्रमध्ये च कर्मणा तथा वरप्रसादेन लक्ष्मीकान्तं वदाम्यहं। कृष्णे शिलातरे यत्र सूक्ष्मं चक्रं च दृश्यते सौभाग्यं सन्ततिं धत्ते सर्वसौख्यं ददाति च। वासुदेवस्य चिह्नानि दृष्ट्वा पापै प्रमुच्यते। श्रीधरः सुकरे वामे हरिर्वर्णस्तु दृश्यते। वराहरूपिणं देवं कूर्माङ्गैरभिचिह्नितं गोपदं तत्र दृश्येत वराहं वामनं तथा। पीत्रवर्णं तु देवानां रक्तवर्णं भयावहं। नारसिंहो भवेद्देवो मोक्षदां च प्रकीर्तितं। शङ्खचक्रगदा कूर्म शङ्खो यत्र प्रदिश्यते। शङ्खवर्णस्य देवानां वामे देवस्य लक्षणं। दामोदरं तथा स्थूलं मध्ये चक्रं प्रतिष्ठितं। पूर्वद्वारेण संकीर्ण पीतरेखा च दृश्यते। छत्राकारे भवेद्राज्यं वर्तुले च महाश्रियः। चिपटे च महादुःखं शूलाग्रे तुरलं ध्रुवं। ललाटे शेषभोगस्तु शिरोपरि सुकाञ्चनं। चक्रकाञ्चनवर्णानां वामदेवस्य लक्षणं। वामपार्श्वे च वै चक्रे कृष्णवर्णस्तु पिङ्गलं। लक्ष्मीनृसिंहदेवानां पृथक् वर्णस्तु दृश्यते। श्रीविष्णोः शतनाम स्तोत्रम्। नारद उवाच
ॐ वासुदेवं हृषीकेशं वामनं जलसायिनं जनार्दनं हरिकृष्णं श्रीवक्षं गरुडध्वजं वाराहं पुण्डरीकाक्षं नृसिंहं नरकान्तकम् अव्यक्तं शाश्वतं विष्णुम् अनन्तं अजमव्ययं नारायणं गदाधक्षं गोविन्दं कीर्तिभाजनं गोवर्धनोधरं देवं भूधरं भुवनेश्वरं वेत्तारं यज्ञपुरुषं यज्ञेशं यज्ञवाहकं चक्रपाणिं गदापाणिं शङ्खपाणिं नरोत्तमं वैकुण्ठं दुष्टदमनं भूगर्भं पीतवाससं त्रिविक्रमं त्रिकालज्ञं त्रिमूर्तिं नन्दिकेश्वरं रामं रामं हयग्रीवं भीमं रौद्रं भवोद्भवं श्रीपतिं श्रीधरं श्रीशं मङ्गलं मङ्गलायुधं दामोदरं दमोपेतं केशवं केशिसूदनं वरेण्यं वरदं विष्णुं आनन्दं वसुदेवजं हिरण्यरेतसं दीप्तं पुराणं पुरुषोत्तमं सकलं निष्कलं शुद्धं निर्गुणं गुणशाश्वतं हिरण्यतनुसङ्काशं सूर्यायुत्समप्रभं मेघश्यामं चतुर्बाहुं कुशलं कमलेक्षणं ज्योतिरूपमरूपं च स्वरूपं रूपसंस्थितं सर्वज्ञं सर्वरूपस्थं सर्वेषां सर्वतोमुखं ज्ञानं कूटस्थलमचलं ज्ञानदं परमं प्रभुं योगीशां योगनिष्णातं योगिनं योगरूपिणम् ईश्वरं सर्वभूतानां वन्दे भूतमयं प्रभुम् इति नाम शतं दिव्यं वैष्णवं खलु पापहं व्यासेन कथितं पूर्वं सर्वपापप्रणाशनं यः पठेत् प्रातरुत्थाय स भवेद् वैष्णवो नरः सर्वपापविशुद्धात्मा विष्णुसायुज्यमवाप्नुयात् चान्द्रायण सहस्राणि कन्यादानि शतानि च गवां लक्षसहस्राणि मुक्तिभागी भवेन्नरः अश्वमेधायुतं पुण्यं फलं प्राप्नोति मानवः। श्रीविष्णुस्तोत्रम् अर्जुन उवाच किं नु नाम सहस्राणि जपते च पुनः पुनः यानि नामानि दिव्यानि तानि चाचक्ष केशव। श्रीभगवानुवाच मत्स्यं कूर्मं वराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमालिं हलायुधं गोवर्धनं हृषीकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदांगं गरुडध्वजं अनन्तं कृष्णगोपालं जपतो नास्ति पातकं गवां कोटिप्रदानस्य अश्वमेधशतस्य च कन्यादानसहस्राणां फलं प्राप्नोति मानवः। अमायां वा पौर्णमास्याम् एकादश्यां तथैव च सन्ध्याकाले स्मरे नित्यं प्रातः काले तथैव च मध्याह्ने च जपन् नित्यं सर्वपापैः प्रमुच्यते। श्रीशालिग्रामस्तोत्रम् ॐ अस्य श्री शालिग्रामस्तोत्रमन्त्रस्य श्री भगवान् ऋषिः नारायणो देवता अनुष्टुप् छन्दः श्री शालिग्रामस्तोत्रमन्त्र जपे विनियोगः। युधिष्ठिरुवाच
श्रीदेवदेव देवेश देवतार्चनमुत्तमं तत्सर्वं श्रोतुमिच्छामि ब्रूहि मे पुरुषोत्तमा। श्रीभगवानुवाच गण्डक्यां चोत्तरे तीरे गिरिराजस्य दक्षिणे दशयोजनविस्तीर्णा महाक्षेत्रवसुन्धरा। सालग्रामो भवेद्देवो देवी द्वारावती भवेत्। उभयो संगमो यत्र मुक्तिस्तत्र न संशयः। सालग्रामशिला यत्र यत्र द्वारावती शिला। उभयो संगमो यत्र मुक्तिस्तत्र न संशयः। आजन्मकृत पापानां प्रायश्चित्तं य इच्छति सालग्रामशिलावारि पापहारी नमोस्तुते। अकाल मृत्युहरणं सर्वव्याधिविनाशनं विष्णोः पादोदकं पीत्वा शिरसा धारयाम्यहं। शङ्खमध्ये स्थितं तूयं भ्रामितं केशवोपरि। अङ्गलग्नं मनुष्याणां ब्रह्महत्यादिकं दहेत्। स्नानोदकं पिबे नित्यं चक्राङ्कितशिलोद्भवं। प्रक्षालयुत्शुद्धं तत्तूयं ब्रह्महत्यां व्यपोहति। अग्निष्टोमसहस्राणि वाचपेयशतानि च सम्यक् फलमवाप्नोति विष्णुर्नैवेद्यभक्षणात्। नैवेद्ययुक्तां तुलसीं च मिश्रितां विशेषतः पादजलेन विष्णोः योष्णाति नित्यं पुरतो मुरारे। प्राप्नोति यज्ञायुतकोटिपुण्यं खण्डिता स्फुटिता भिन्ना वह्नि दग्धास्तथैव च। सालग्रामशिला यत्र यत्र दोषो न विद्यते न मन्त्रः पूजनं नैव न तीर्थं न च भावना न स्तुतिर्नोपचारस्य सालग्रामशिलार्चने। ब्रह्महत्यादिकं पापं मनोवाक्ययसम्भवं शीघ्रं नश्यन्ति तत्सर्वं सालग्रामशिलार्चनात्। नानावर्णमयं चैव नानाभोगेन वेष्टितं तथा वरप्रसादेन लक्ष्मीकान्तं वदाम्यहं। नारायणोद्भवो देवश्चक्रमध्ये च कर्मणा तथा वरप्रसादेन लक्ष्मीकान्तं वदाम्यहं। कृष्णे शिलातरे यत्र सूक्ष्मं चक्रं च दृश्यते सौभाग्यं सन्ततिं धत्ते सर्वसौख्यं ददाति च। वासुदेवस्य चिह्नानि दृष्ट्वा पापै प्रमुच्यते। श्रीधरः सुकरे वामे हरिर्वर्णस्तु दृश्यते। वराहरूपिणं देवं कूर्माङ्गैरभिचिह्नितं गोपदं तत्र दृश्येत वराहं वामनं तथा। पीत्रवर्णं तु देवानां रक्तवर्णं भयावहं। नारसिंहो भवेद्देवो मोक्षदां च प्रकीर्तितं। शङ्खचक्रगदा कूर्म शङ्खो यत्र प्रदिश्यते। शङ्खवर्णस्य देवानां वामे देवस्य लक्षणं। दामोदरं तथा स्थूलं मध्ये चक्रं प्रतिष्ठितं। पूर्वद्वारेण संकीर्ण पीतरेखा च दृश्यते। छत्राकारे भवेद्राज्यं वर्तुले च महाश्रियः। चिपटे च महादुःखं शूलाग्रे तु रणं ध्रुवं। ललाटे शेषभोगस्तु शिरोपरि सुकाञ्चनं। चक्रकाञ्चनवर्णानां वामदेवस्य लक्षणं। वामपार्श्वे च वै चक्रे कृष्णवर्णस्तु पिङ्गलं। लक्ष्मीनृसिंहदेवानां पृथक् वर्णस्तु दृश्यते। श्रीविष्णोः शतनाम स्तोत्रम्। नारद उवाच ॐ वासुदेवं हृषीकेशं
वामनं जलसायिनं जनार्दनं हरिकृष्णं श्रीवक्षं गरुडध्वजं वाराहं पुण्डरीकाक्षं नृसिंहं नरकान्तकम् अव्यक्तं शाश्वतं विष्णुम् अनन्तं अजमव्ययं नारायणं गदाधक्षं गोविन्दं कीर्तिभाजनं गोवर्धनोधरं देवं भूधरं भुवनेश्वरं वेत्तारं यज्ञपुरुषं यज्ञेशं यज्ञवाहकं चक्रपाणिं गदापाणिं शङ्खपाणिं नरोत्तमं वैकुण्ठं दुष्टदमनं भूगर्भं पीतवाससं त्रिविक्रमं त्रिकालज्ञं त्रिमूर्तिं नन्दिकेश्वरं रामं रामं हयग्रीवं भीमं रौद्रं भवोद्भवं श्रीपतिं श्रीधरं श्रीशं मङ्गलं मङ्गलायुधं दामोदरं दमोपेतं केशवं केशिसूदनं वरेण्यं वरदं विष्णुं आनन्दं वसुदेवजं हिरण्यरेतसं दीप्तं पुराणं पुरुषोत्तमं सकलं निष्कलं शुद्धं निर्गुणं गुणशाश्वतं हिरण्यतनुसङ्काशं सूर्यायुत्समप्रभं मेघश्यामं चतुर्बाहुं कुशलं कमलेक्षणं ज्योतिरूपमरूपं च स्वरूपं रूपसंस्थितं सर्वज्ञं सर्वरूपस्थं सर्वेषां सर्वतोमुखं ज्ञानं कूटस्थलमचलं ज्ञानदं परमं प्रभुं योगीशं योगनिष्णातं योगिनं योगरूपिणम् ईश्वरं सर्वभूतानां वन्दे भूतमयं प्रभुम् इति नाम शतं दिव्यं वैष्णवं खलु पापहं व्यासेन कथितं पूर्वं सर्वपापप्रणाशनं यः पठेत् प्रातरुत्थाय स भवेद् वैष्णवो नरः सर्वपापविशुद्धात्मा विष्णुसायुज्यमवाप्नुयात् चान्द्रायण सहस्राणि कन्यादानि शतानि च गवां लक्षसहस्राणि मुक्तिभागी भवेन्नरः अश्वमेधायुतं पुण्यं फलं प्राप्नोति मानवः। श्रीविष्णुस्तोत्रम् अर्जुन उवाच किं नु नाम सहस्राणि जपते च पुनः पुनः यानि नामानि दिव्यानि तानि चाचक्ष केशव। श्रीभगवानुवाच मत्स्यं कूर्मं वराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमालिं हलायुधं गोवर्धनं हृषीकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदांगं गरुडध्वजं अनन्तं कृष्णगोपालं जपतु नास्ति पातकं गवां कोटिप्रदानस्य अश्वमेधशतस्य च कन्यादानसहस्राणां फलं प्राप्नोति मानवः। अमायां वा पौर्णमास्याम् एकादश्यां तथैव च सन्ध्याकाले स्मरे नित्यं प्रातः काले तथैव च मध्याह्ने च जपन् नित्यं सर्वपापैः प्रमुच्यते। श्रीशालिग्रामस्तोत्रम् ॐ अस्य श्री शालिग्रामस्तोत्रमन्त्रस्य श्रीभगवान् ऋषिः नारायणो देवता अनुष्टुप् छन्दः श्रीशालिग्रामस्तोत्रमन्त्रजपे विनियोगः। युधिष्ठिरुवाच श्रीदेवदेव देवेश देवतार्चनमुत्तमम्
तत्सर्वं श्रोतुमिच्छामि ब्रूहि मे पुरुषोत्तम। श्रीभगवानुवाच गण्डक्यां चोत्तरे तीरे गिरिराजस्य दक्षिणे दशयोजनविस्तीर्णा महाक्षेत्रवसुन्धरा। सालग्रामो भवेद्देवो देवी द्वारावती भवेत्। उभयो संगमो यत्र मुक्तिस्तत्र न संशयः। सालग्रामशिला यत्र यत्र द्वारावती शिला। उभयो संगमो यत्र मुक्तिस्तत्र न संशयः। आजन्मकृत पापानां प्रायश्चित्तं य इच्छति सालग्रामशिलावारे पापहारी नमोस्तुते। अकाल मृत्युहरणं सर्वव्याधिविनाशनं विष्णोः पादोदकं पीत्वा शिरसा धारयाम्यहं। शङ्खमध्ये स्थितं तूयं भ्रामितं केशवोपरि। अंगलग्नं मनुष्याणां ब्रह्महत्यादिकं दहेत्। स्नानोदकं पिबे नित्यं चक्राङ्कितशिलोद्भवं। प्रक्षालयुत्शुद्धं तत्तूयं ब्रह्महत्यां व्यपोहति। अग्निष्टोमसहस्राणि वाचपेयशतानि च सम्यक् फलमवाप्नोति विष्णुर्नैवेद्यभक्षणात्। नैवेद्ययुक्तां तुलसीं च मिश्रितां विशेषतः पादजलेन विष्णोः योष्णाति नित्यं पुरतो मुरारे। प्राप्नोति यज्ञायुतकोटिपुण्यं खण्डिता स्फुटिता भिन्ना वह्नि दग्धास्तथैव च। सालग्रामशिला यत्र यत्र दोषो न विद्यते न मन्त्रः पूजनं नैव न तीर्थं न च भावना न स्तुतिर्नोपचारस्य सालग्रामशिलार्चने। ब्रह्महत्यादिकं पापं मनोवाक्ययसम्भवं शीघ्रं नश्यन्ति तत्सर्वं सालग्रामशिलार्चनात्। नानावर्णमयं चैव नानाभोगेन वेष्टितं तथा वरप्रसादेन लक्ष्मीकान्तं वदाम्यहं। नारायणोद्भवो देवश्चक्रमध्ये च कर्मणा तथा वरप्रसादेन लक्ष्मीकान्तं वदाम्यहं। कृष्णे शिलातरे यत्र सूक्ष्मं चक्रं च दृश्यते सौभाग्यं सन्ततिं धत्ते सर्वसौख्यं ददाति च। वासुदेवस्य चिह्नानि दृष्ट्वा पापै प्रमुच्यते। श्रीधरः सुकरे वामे हरिर्वर्णस्तु दृश्यते। वराहरूपिणं देवं कूर्माङ्गैरभिचिह्नितं गोपदं तत्र दृश्येत वराहं वामनं तथा। पीत्रवर्णं तु देवानां रक्तवर्णं भयावहं। नारसिंहो भवेद्देवो मोक्षदं च प्रकीर्तितं। शङ्खचक्रगदा कूर्म शङ्खो यत्र प्रदिश्यते। शङ्खवर्णस्य देवानां वामे देवस्य लक्षणं। दामोदरं तथा स्थूलं मध्ये चक्रं प्रतिष्ठितं। पूर्वद्वारेण संकीर्णा पीतरेखा च दृश्यते। छत्राकारे भवेद्राज्यं वर्तुले च महाश्रियः। चिपटे च महादुःखं शूलाग्रे तु रणं ध्रुवं। ललाटे शेषभोगस्तु शिरोपरि सुकाञ्चनं। चक्रकाञ्चनवर्णानां वामदेवस्य लक्षणं। वामपार्श्वे च वै चक्रे कृष्णवर्णस्तु पिङ्गलं। लक्ष्मीनृसिंहदेवानां पृथक् वर्णस्तु दृश्यते। श्रीविष्णोः शतनाम स्तोत्रम्। नारद उवाच ॐ वासुदेवं हृषीकेशं वामनं जलसायिनं जनार्दनं हरिकृष्णं
श्रीवक्षं गरुडध्वजं वाराहं पुण्डरीकाक्षं नृसिंहं नरकान्तकम् अव्यक्तं शाश्वतं विष्णुम् अनन्तं अजमव्ययम् नारायणं गदाधक्षं गोविन्दं कीर्तिभाजनं गोवर्धनोधरं देवं भूधरं भुवनेश्वरं वेत्तारं यज्ञपुरुषं यज्ञेशं यज्ञवाहकं चक्रपाणिं गदापाणिं शङ्खपाणिं नरोत्तमं वैकुण्ठं दुष्टदमनं भूगर्भं पीतवाससं त्रिविक्रमं त्रिकालज्ञं त्रिमूर्तिं नन्दिकेश्वरं रामं रामं हयग्रीवं भीमं रौद्रं भवोद्भवं श्रीपतिं श्रीधरं श्रीशं मङ्गलं मङ्गलायुधं दामोदरं दमोपेतं केशवं केशिसूदनं वरेण्यं वरदं विष्णुं आनन्दं वसुदेवजं हिरण्यरेतसं दीप्तं पुराणं पुरुषोत्तमं सकलं निष्कलं शुद्धं निर्गुणं गुणशाश्वतं हिरण्यतनुसङ्काशं सूर्यायुत्समप्रभं मेघश्यामं चतुर्बाहुं कुशलं कमलेक्षणं ज्योतिरूपमरूपं च स्वरूपं रूपसंस्थितं सर्वज्ञं सर्वरूपस्थं सर्वेषां सर्वतोमुखं ज्ञानं कूटस्थलमचलं ज्ञानदं परमं प्रभुं योगीशं योगनिष्णातं योगिनं योगरूपिणम् ईश्वरं सर्वभूतानां वन्दे भूतमयं प्रभुम् इति नाम शतं दिव्यं वैष्णवं खलु पापहं व्यासेन कथितं पूर्वं सर्वपापप्रणाशनं यः पठेत् प्रातरुत्थाय स भवेद् वैष्णवो नरः सर्वपापविशुद्धात्मा विष्णुसायुज्यमवाप्नुयात् चान्द्रायण सहस्राणि कन्यादानि शतानि च गवां लक्षसहस्राणि मुक्तिभागी भवेन्नरः अश्वमेधायुतं पुण्यं फलं प्राप्नोति मानवः। श्रीविष्णुस्तोत्रम् अर्जुन उवाच किं नु नाम सहस्राणि जपते च पुनः पुनः यानि नामानि दिव्यानि तानि चाचक्ष केशव। श्रीभगवानुवाच मत्स्यं कूर्मं वराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमालिं हलायुधं गोवर्धनं हृषीकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदांगं गरुडध्वजं अनन्तं कृष्णगोपालं जपतो नास्ति पातकं गवां कोटिप्रदानस्य अश्वमेधशतस्य च कन्यादानसहस्राणां फलं प्राप्नोति मानवः। अमायां वा पौर्णमास्याम् एकादश्यां तथैव च सन्ध्याकाले स्मरे नित्यं प्रातः काले तथैव च मध्याह्ने च जपन् नित्यं सर्वपापैः प्रमुच्यते। श्रीशालिग्रामस्तोत्रम् ॐ अस्य श्री शालिग्रामस्तोत्रमन्त्रस्य श्रीभगवान् ऋषिः नारायणो देवता अनुष्टुप् छन्दः श्रीशालिग्रामस्तोत्रमन्त्रजपे विनियोगः। युधिष्ठिरुवाच श्रीदेवदेव देवेश देवतार्चनमुत्तमं तत्सर्वं श्रोतुमिच्छामि
ब्रूहि मे पुरुषोत्तम। श्रीभगवानुवाच गण्डक्यां चोत्तरे तीरे गिरिराजस्य दक्षिणे दशयोजनविस्तीर्णा महाक्षेत्रवसुन्धरा। सालग्रामो भवेद्देवो देवी द्वारावती भवेत्। उभयो संगमो यत्र मुक्तिस्तत्र न संशयः। सालग्रामशिला यत्र यत्र द्वारावती शिला। उभयो संगमो यत्र मुक्तिस्तत्र न संशयः। आजन्मकृत पापानां प्रायश्चित्तं य इच्छति सालग्रामशिलावारि पापहारी नमोस्तुते। अकाल मृत्युहरणं सर्वव्याधिविनाशनं विष्णोः पादोदकं पीत्वा शिरसा धारयाम्यहं। शङ्खमध्ये स्थितं तूयं भ्रामितं केशवोपरि। अंगलग्नं मनुष्याणां ब्रह्महत्यादिकं दहेत्। स्नानोदकं पिबे नित्यं चक्राङ्कितशिलोद्भवं। प्रक्षालयुत्शुद्धं तत्तूयं ब्रह्महत्यां व्यपोहति। अग्निष्टोमसहस्राणि वाचपेयशतानि च सम्यक् फलमवाप्नोति विष्णोर्नैवेद्यभक्षणात्। नैवेद्ययुक्तां तुलसीं च मिश्रितां विशेषतः पादजलेन विष्णोः योष्णाति नित्यं पुरतो मुरारे। प्राप्नोति यज्ञायुतकोटिपुण्यं खण्डिता स्फुटिता भिन्ना वह्नि दग्धास्तथैव च। सालग्रामशिला यत्र यत्र दोषो न विद्यते न मन्त्रः पूजनं नैव न तीर्थं न च भावना न स्तुतिर्नोपचारस्य सालग्रामशिलार्चने। ब्रह्महत्यादिकं पापं मनोवाक्ययसम्भवं शीघ्रं नश्यन्ति तत्सर्वं सालग्रामशिलार्चनात्। नानावर्णमयं चैव नानाभोगेन वेष्टितं तथा वरप्रसादेन लक्ष्मीकान्तं वदाम्यहं। नारायणोद्भवो देवश्चक्रमध्ये च कर्मणा तथा वरप्रसादेन लक्ष्मीकान्तं वदाम्यहं। कृष्णे शिलातरे यत्र सूक्ष्मं चक्रं च दृश्यते सौभाग्यं सन्ततिं धत्ते सर्वसौख्यं ददाति च। वासुदेवस्य चिह्नानि दृष्ट्वा पापै प्रमुच्यते। श्रीधरः सुकरे वामे हरिर्वर्णस्तु दृश्यते। वराहरूपिणं देवं कूर्माङ्गैरभिचिह्नितं गोपदं तत्र दृश्येत वराहं वामनं तथा। पीत्रवर्णं तु देवानां रक्तवर्णं भयावहं। नारसिंहो भवेद्देवो मोक्षदं च प्रकीर्तितं। शङ्खचक्रगदा कूर्म शङ्खो यत्र प्रदिश्यते। शङ्खवर्णस्य देवानां वामे देवस्य लक्षणं। दामोदरं तथा स्थूलं मध्ये चक्रं प्रतिष्ठितं। पूर्वद्वारेण संकीर्णा पीतरेखा च दृश्यते। छत्राकारे भवेद्राज्यं वर्तुले च महाश्रियः। चिपटे च महादुःखं शूलाग्रे तुरणं ध्रुवं। ललाटे शेषभोगस्तु शिरोपरि सुकाञ्चनं। चक्रकाञ्चनवर्णानां वामदेवस्य लक्षणं। वामपार्श्वे च वै चक्रे कृष्णवर्णस्तु पिङ्गलं। लक्ष्मीनृसिंहदेवानां पृथक् वर्णस्तु दृश्यते।